श्रीगणेशाय नमः। ॐ माता पार्वत्यै नमः। त्वं माता जगतां पितापि च हरः सर्वे इमे बालकास्तस्मात् त्वच्छिशुभावत सुरगणनास्त्येव ते सम्भ्रमा। मातस्त्वं शिवसुन्दरी त्रिजगतां लज्जा स्वरूपायत। तस्मात् त्वं जय देवी रक्ष धरणीं गौरी प्रसीदस्व नः। त्वमात्मा त्वं ब्रह्म त्रिगुणरहितं विश्वजननी स्वयं भूत्वा योषित् पुरुषविषयाहो जगति च। करोष्येवं क्रीडां स्वगुणवशतस्ते च जननी। वदन्ति त्वा लोकाः स्मर हरवर स्वामी रमणीम्। त्वं स्वेच्छावशतः कदा प्रतिभवस्यं शेन शम्भु उमा न स्त्रीरूपेण शिवे स्वयं विहरसि त्रैलोक्यसम्मोहिनी। सैव त्वं निजलीलया प्रति भवन् कृष्ण कदाचित् पुमान् शम्भुं सम्परिकल्प्य चात्ममहिषी राधारमस्यम्बिके। प्रसीद मातरदेवेशि जगद्रक्षणकारिणि। विरम त्वमिदानीं तु धरणी रक्षणाय वै। ॐ माता पार्वत्यै नमः। ॐ माता पार्वत्यै नमः। गौरीं नमामि वरदां शान्तरूपां भद्रां प्रसन्नवदनां करुणास्वरूपाम्। अम्बां उमां हरसखीं गिरिजां प्रसन्नां भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि ललितां मणिभूषिताङ्गीं शीलां शुभां सुमधुरस्मितचारुनेत्रां। सौम्यां शिवां मृदुलगात्रविलासिनीं तां भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि हिमराजसुतां मनोज्ञां शम्भुप्रियां शिवनाथ सुपूजिताङ्गीं। कार्तिकेयजननीं गणनाथ मातां भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि मधुरां स्मितचारुवक्त्रां वागीश्वरीं सुशान्तां कमलायताक्षीं। सौम्यां शिवां श्रुतिविभावितपुण्यरूपां भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि सुखदां धनधान्यदात्रीं ज्ञानप्रदां तनयसन्ततिसिद्धिदात्रीं। बुद्धिशक्तिस्थिरता स्वविवेकदात्रीं भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि जननीं भुवनत्रयस्य योगीश्वरैः सुरगणैर्मुनिभिश्च सेव्यां। विश्वेश्वरीं सकलमङ्गलदायिनीं तां भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि सततं हृदि भावयामि। गौरीं नमामि सततं मनसा स्मरामि। गौरीं नमामि सततं हृदि चिन्तयामि।
गौरीं नमामि सततं मनसा भजामि। गौरीं नमामि वरदां शान्तरूपां, भद्रां प्रसन्नवदनां करुणास्वरूपाम्। अम्बां उमां हरसखीं गिरिजां प्रसन्नां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि ललितां मणिभूषिताङ्गीं, शीलां शुभां सुमधुरस्मितचारुनेत्रां, सौम्यां शिवां मृदुलगात्रविलासिनीं तां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि हिमराजसुतां मनोज्ञां, शम्भुप्रियां शिवनाथसुपूजिताङ्गीं, कार्तिकेयजननीं गणनाथमातां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि मधुरां स्मितचारुवक्त्रां, वागीश्वरीं सुशान्तां कमलायताक्षीं, सौम्यां शिवां श्रुतिविभावितपुण्यरूपां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि सुखदां धनधान्यदात्रीं, ज्ञानप्रदां तनयसन्ततिसिद्धिदात्रीं, बुद्धिशक्तिस्थिरता स्वविवेकदात्रीं, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि जननीं भुवनत्रयस्य, योगीश्वरैस्सुरगणैर्मुनिभिश्च सेव्यां, विश्वेश्वरीं सकलमङ्गलदायिनीं तां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि सततं हृदि भावयामि, गौरीं नमामि सततं मनसा स्मरामि, गौरीं नमामि सततं हृदि चिन्तयामि, गौरीं नमामि सततं मनसा भजामि। गौरीं नमामि वरदां शान्तरूपां, भद्रां प्रसन्नवदनां करुणास्वरूपाम्। अम्बां उमां हरसखीं गिरिजां प्रसन्नां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि ललितां मणिभूषिताङ्गीं, शीलां शुभां सुमधुरस्मितचारुनेत्रां, सौम्यां शिवां मृदुलगात्रविलासिनीं तां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि हिमराजसुतां मनोज्ञां, शम्भुप्रियां शिवनाथसुपूजिताङ्गीं, कार्तिकेयजननीं गणनाथमातां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि मधुरां स्मितचारुवक्त्रां, वागीश्वरीं सुशान्तां कमलायताक्षीं, सौम्यां शिवां श्रुतिविभावितपुण्यरूपां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि सुखदां धनधान्यदात्रीं, ज्ञानप्रदां तनयसन्ततिसिद्धिदात्रीं, बुद्धिशक्तिस्थिरता स्वविवेकदात्रीं, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि जननीं भुवनत्रयस्य, योगीश्वरैस्सुरगणैर्मुनिभिश्च सेव्यां, विश्वेश्वरीं सकलमङ्गलदायिनीं तां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि सततं हृदि भावयामि,
गौरीं नमामि सततं मनसा स्मरामि। गौरीं नमामि सततं हृदि चिन्तयामि। गौरीं नमामि सततं मनसा भजामि। गौरीं नमामि वरदां शान्तरूपां, भद्रां प्रसन्नवदनां करुणास्वरूपाम्। अम्बां उमां हरसखीं गिरिजां प्रसन्नां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि ललितां मणिभूषिताङ्गीं, शीलां शुभां सुमधुरस्मितचारुनेत्रां, सौम्यां शिवां मृदुलगात्रविलासिनीं तां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि हिमराजसुतां मनोज्ञां, शम्भुप्रियां शिवनाथसुपूजिताङ्गीं, कार्तिकेयजननीं गणनाथमातां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि मधुरां स्मितचारुवक्त्रां, वागीश्वरीं सुशान्तां कमलायताक्षीं, सौम्यां शिवां श्रुतिविभावितपुण्यरूपां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि सुखदां धनधान्यदात्रीं, ज्ञानप्रदां तनयसन्ततिसिद्धिदात्रीं, बुद्धिशक्तिस्थिरता स्वविवेकदात्रीं, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि जननीं भुवनत्रयस्य, योगीश्वरैः सुरगणैर्मुनिभिश्च सेव्यां, विश्वेश्वरीं सकलमङ्गलदायिनीं तां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि सततं हृदि भावयामि। गौरीं नमामि सततं मनसा स्मरामि। गौरीं नमामि सततं हृदि चिन्तयामि। गौरीं नमामि सततं मनसा भजामि। गौरीं नमामि वरदां शान्तरूपां, भद्रां प्रसन्नवदनां करुणास्वरूपाम्। अम्बां उमां हरसखीं गिरिजां प्रसन्नां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि ललितां मणिभूषिताङ्गीं, शीलां शुभां सुमधुरस्मितचारुनेत्रां, सौम्यां शिवां मृदुलगात्रविलासिनीं तां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि हिमराजसुतां मनोज्ञां, शम्भुप्रियां शिवनाथसुपूजिताङ्गीं, कार्तिकेयजननीं गणनाथमातां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि मधुरां स्मितचारुवक्त्रां, वागीश्वरीं सुशान्तां कमलायताक्षीं, सौम्यां शिवां श्रुतिविभावितपुण्यरूपां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि सुखदां धनधान्यदात्रीं, ज्ञानप्रदां तनयसन्ततिसिद्धिदात्रीं, बुद्धिशक्तिस्थिरता स्वविवेकदात्रीं, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि जननीं भुवनत्रयस्य, योगीश्वरैः सुरगणैर्मुनिभिश्च सेव्यां, विश्वेश्वरीं सकलमङ्गलदायिनीं तां,
भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि सततं हृदि भावयामि। गौरीं नमामि सततं मनसा स्मरामि। गौरीं नमामि सततं हृदि चिन्तयामि। गौरीं नमामि सततं मनसा भजामि। गौरीं नमामि वरदां शान्तरूपां। भद्रां प्रसन्नवदनां करुणास्वरूपाम्। अम्बां उमां हरसखीं गिरिजां प्रसन्नां। भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि ललितां मणिभूषिताङ्गीं। शीलां शुभां सुमधुरस्मितचारुनेत्रां। सौम्यां शिवां मृदुलगात्रविलासिनीं तां। भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि हिमराजसुतां मनोज्ञां। शम्भुप्रियां शिवनाथसुपूजिताङ्गीं। कार्तिकेयजननीं गणनाथमातां। भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि मधुरां स्मितचारुवक्त्रां। वागीश्वरीं सुशान्तां कमलायताक्षीं। सौम्यां शिवां श्रुतिविभावितपुण्यरूपां। भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि सुखदां धनधान्यदात्रीं। ज्ञानप्रदां तनयसन्ततिसिद्धिदात्रीं। बुद्धिशक्तिस्थिरता स्वविवेकदात्रीं। भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि जननीं भुवनत्रयस्य। योगीश्वरैः सुरगणैर्मुनिभिश्च सेव्यां। विश्वेश्वरीं सकलमङ्गलदायिनीं तां। भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि सततं हृदि भावयामि। गौरीं नमामि सततं मनसा स्मरामि। गौरीं नमामि सततं हृदि चिन्तयामि। गौरीं नमामि सततं मनसा भजामि। गौरीं नमामि वरदां शान्तरूपां। भद्रां प्रसन्नवदनां करुणास्वरूपाम्। अम्बां उमां हरसखीं गिरिजां प्रसन्नां। भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि ललितां मणिभूषिताङ्गीं। शीलां शुभां सुमधुरस्मितचारुनेत्रां। सौम्यां शिवां मृदुलगात्रविलासिनीं तां। भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि हिमराजसुतां मनोज्ञां। शम्भुप्रियां शिवनाथसुपूजिताङ्गीं। कार्तिकेयजननीं गणनाथमातां। भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि मधुरां स्मितचारुवक्त्रां। वागीश्वरीं सुशान्तां कमलायताक्षीं। सौम्यां शिवां श्रुतिविभावितपुण्यरूपां। भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि सुखदां धनधान्यदात्रीं। ज्ञानप्रदां तनयसन्ततिसिद्धिदात्रीं। बुद्धिशक्तिस्थिरता स्वविवेकदात्रीं। भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि जननीं भुवनत्रयस्य।
योगीश्वरेश्वरगणैर्मुनिभिश्च सेव्यां विश्वेश्वरीं सकलमङ्गलदायिनीं तां भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि सततं हृदि भावयामि, गौरीं नमामि सततं मनसा स्मरामि, गौरीं नमामि सततं हृदि चिन्तयामि, गौरीं नमामि सततं मनसा भजामि। गौरीं नमामि वरदां शान्तरूपां, भद्रां प्रसन्नवदनां करुणास्वरूपाम्, अम्बां उमां हरसखीं गिरिजां प्रसन्नां भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि ललितां मणिभूषिताङ्गीं, शीलां शुभां सुमधुरस्मितचारुनेत्रां, सौम्यां शिवां मृदुलगात्रविलासिनीं तां भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि हिमराजसुतां मनोज्ञां, शम्भुप्रियां शिवनाथसुपूजिताङ्गीं, कार्तिकेयजननीं गणनाथमातां भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि मधुरां स्मितचारुवक्त्रां, वागीश्वरीं सुशान्तां कमलायताक्षीं, सौम्यां शिवां श्रुतिविभावितपुण्यरूपां भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि सुखदां धनधान्यदात्रीं, ज्ञानप्रदां तनयसन्ततिसिद्धिदात्रीं, बुद्धिशक्तिस्थिरता स्वविवेकदात्रीं भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि जननीं भुवनत्रयस्य, योगीश्वरेश्वरगणैर्मुनिभिश्च सेव्यां विश्वेश्वरीं सकलमङ्गलदायिनीं तां भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि सततं हृदि भावयामि, गौरीं नमामि सततं मनसा स्मरामि, गौरीं नमामि सततं हृदि चिन्तयामि, गौरीं नमामि सततं मनसा भजामि। गौरीं नमामि वरदां शान्तरूपां, भद्रां प्रसन्नवदनां करुणास्वरूपाम्, अम्बां उमां हरसखीं गिरिजां प्रसन्नां भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि ललितां मणिभूषिताङ्गीं, शीलां शुभां सुमधुरस्मितचारुनेत्रां, सौम्यां शिवां मृदुलगात्रविलासिनीं तां भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि हिमराजसुतां मनोज्ञां, शम्भुप्रियां शिवनाथसुपूजिताङ्गीं, कार्तिकेयजननीं गणनाथमातां भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि मधुरां स्मितचारुवक्त्रां, वागीश्वरीं सुशान्तां कमलायताक्षीं, सौम्यां शिवां श्रुतिविभावितपुण्यरूपां भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि सुखदां धनधान्यदात्रीं, ज्ञानप्रदां तनयसन्ततिसिद्धिदात्रीं, बुद्धिशक्तिस्थिरता स्वविवेकदात्रीं
भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि जननीं भुवनत्रयस्य, योगीश्वरैः सुरगणैर्मुनिभिश्च सेव्यां। विश्वेश्वरीं सकलमङ्गलदायिनीं तां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि सततं हृदि भावयामि, गौरीं नमामि सततं मनसा स्मरामि। गौरीं नमामि सततं हृदि चिन्तयामि, गौरीं नमामि सततं मनसा भजामि। गौरीं नमामि वरदां शान्तरूपां, भद्रां प्रसन्नवदनां करुणास्वरूपाम्। अम्बां उमां हरसखीं गिरिजां प्रसन्नां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि ललितां मणिभूषिताङ्गीं, शीलां शुभां सुमधुरस्मितचारुनेत्रां। सौम्यां शिवां मृदुलगात्रविलासिनीं तां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि हिमराजसुतां मनोज्ञां, शम्भुप्रियां शिवनाथसुपूजिताङ्गीं। कार्तिकेयजननीं गणनाथमातां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि मधुरां स्मितचारुवक्त्रां, वागीश्वरीं सुशान्तां कमलायताक्षीं। सौम्यां शिवां श्रुतिविभावितपुण्यरूपां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि सुखदां धनधान्यदात्रीं, ज्ञानप्रदां तनयसन्ततिसिद्धिदात्रीं। बुद्धिशक्तिस्थिरता स्वविवेकदात्रीं, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि जननीं भुवनत्रयस्य, योगीश्वरैः सुरगणैर्मुनिभिश्च सेव्यां। विश्वेश्वरीं सकलमङ्गलदायिनीं तां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि सततं हृदि भावयामि, गौरीं नमामि सततं मनसा स्मरामि। गौरीं नमामि सततं हृदि चिन्तयामि, गौरीं नमामि सततं मनसा भजामि। गौरीं नमामि वरदां शान्तरूपां, भद्रां प्रसन्नवदनां करुणास्वरूपाम्। अम्बां उमां हरसखीं गिरिजां प्रसन्नां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि ललितां मणिभूषिताङ्गीं, शीलां शुभां सुमधुरस्मितचारुनेत्रां। सौम्यां शिवां मृदुलगात्रविलासिनीं तां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि हिमराजसुतां मनोज्ञां, शम्भुप्रियां शिवनाथसुपूजिताङ्गीं। कार्तिकेयजननीं गणनाथमातां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि मधुरां स्मितचारुवक्त्रां, वागीश्वरीं सुशान्तां कमलायताक्षीं। सौम्यां शिवां श्रुतिविभावितपुण्यरूपां, भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि सुखदां धनधान्यदात्रीं,
ज्ञानप्रदां तनयसन्ततिसिद्धिदात्रीं बुद्धिशक्तिस्थिरता स्वविवेकदात्रीं भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि जननीं भुवनत्रयस्य योगीश्वरैस्सुरगणैर्मुनिभिश्च सेव्यां विश्वेश्वरीं सकलमङ्गलदायिनीं तां भक्तिप्रदां पार्वतीं शरणं प्रपद्ये। गौरीं नमामि सततं हृदि भावयामि गौरीं नमामि सततं मनसा स्मरामि गौरीं नमामि सततं हृदि चिन्तयामि गौरीं नमामि सततं मनसा भजामि। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि
कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि
कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि
कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि
कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्तकान्तां सुदुर्लभाम्।